नमामि। तर्हि बालकाः, इदानीं वयं क्रीडा अर्थात् संख्यायाः क्रीडा। यथा वयं पूर्वम् 1 तः 20 पर्यन्तम् एकश्वासेन कथितवन्तः। इदानीं 11 तः 30 पर्यन्तम्। यथा पूर्वं श्वासं स्वीकुर्वन्तु, इतोपि मया सह कुर्वन्ति खलु? मेरे साथ आप सबको भी करना है। कुर्वन्तु, सर्वे कुर्वन्तु, श्वासं स्वीकुर्वन्तु। 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24 न। तर्हि यः न वदति तर्हि पराजयः। तर्हि किं वदति? मम पराजयः। पुनः अभ्यासं कुर्वन्तु। 30 पर्यन्तं कथनीयं। 30 पर्यन्तं वदति न? पुनः एकवारम् अभ्यासः। पुनः श्वासं स्वीकुर्वन्तु। 11, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30। मम जयः। यः 30 पर्यन्तं वदति तर्हि किं वदति? मम जयः। वदतु, मम जयः। उत्तमं। तर्हि बालकाः ईदृशम् अभ्यासं कुर्वन्तु। धन्यवादः।